अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। LPG PNG इत्येतयोः युगपत् प्रयोगविषये जातः केन्द्रप्रशासनस्य महत्त्वपूर्णः निर्णयः। सम्बद्धेन मन्त्रालयेन प्रकाशिताधिसूचनानुसारं साम्प्रतं LPG PNG इत्येतयोः युगपत् प्रयोगार्थम् उपभोक्तारः नानुमताः। केन्द्रीय गृहसहकारिता मन्त्री अमित शाहः अद्य असमराज्यं प्रति गन्तुं सिद्धः। असमराज्ये असौ विविध विकास परियोजनानां समुद्घाटनं कुर्यात्। खानापारा स्थले युवशक्तिसमारोहे अपि तस्य स्यात् सम्बोधनम्। पश्चिमेशिया क्षेत्रे वर्धमाने संकटकाले भारतीय नागरिकाणां स्वदेश प्रत्यागमनं निरन्तरं जायमानम्। एयर इंडिया एक्सप्रेस इत्येतौ विमानसमवायौ तावत् इतोपि 270 विशेष विमानसेवाः सञ्चालयिष्यतः। पश्चिमेशिया क्षेत्रे संघर्षजनितः आपीडः निरन्तरं वर्धमानः। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य अन्यदेशान् आरक्ष्य स्ट्रेट ऑफ हॉर्मूज इत्यत्र युद्धपोतानां प्रेषणाय आह्वानम्। ईरान विदेशमन्त्रिणः दृढं वक्तव्यं। खार्गद्वीपम् आलक्ष्य जाते आक्रमणे संयुक्तारबामीरात देशस्य भूमेः जातः प्रयोगः। अथ 4 भारतीय मुष्टिक्रीडकाः अंडर-19 वर्ल्ड बॉक्सिंग फ्यूचर्स कप इत्येतस्याः प्रतियोगितायाः निर्णायकस्पर्धायाम् ऐषमः समर यूथ ओलिम्पिक इत्येतस्य अर्हतापरा अस्ति एषा प्रतियोगिता। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी असमराज्यस्य स्वीय द्विदिवसीय यात्रायाः द्वितीये दिवसे नाम ह्यः शिलांग सिल्चर सम्पथस्य भूमिपूजनं विहितवान्। सम्पथः एषः उत्तरपूर्ववर्ति भारतस्य विशिष्टः चतुष्पथ तीव्रगतिमार्गमयः अस्ति। प्रधानमंत्री करीमगंज जनपदस्य पाथरकाण्डी नगरे नवीनस्य कृषिमहाविद्यालयस्य अपि आधारशिलां स्थापितवान्। एतत् संस्थानम् असमराज्ये कृषिशिक्षायाः अनुसन्धानस्य च तन्त्रं दृढं कुर्यात्। बराक द्रोण्याः समीपवर्ति क्षेत्राणां च छात्रेभ्यः स्वगृह समीपमेव उच्चगुणवत्तामयीं कृषिशिक्षां प्रयच्छेत् इति। प्रधानमंत्री नरेंद्र मोदी स्वयात्राक्रमे पश्चिमबंगालराज्यस्य यात्रां ह्यः सम्पादितवान्। तत्र असौ कोलकातानगरतः अनेकासां विकासपरियोजनानां लोकार्पणं शिलान्यासं च विहितवान्। तत्र प्रधानमंत्री 31,200 किलोमीटर परिमितं खड्गपुर मोरग्राम इति सम्पथं जनेभ्यः उपायनीकृतवान्। असौ हल्दिया टॉक कॉम्प्लेक्स इत्येतेन सम्बद्धस्यापि कार्यजातस्य शुभारम्भं विहितम्। प्रधानमंत्री पुरुलिया इत्यतः दिल्लीं प्रति नवीनम् एक्सप्रेस इति द्रुतगामी रेलयानम् उद्दिश्य अपि हरितपताकां प्रादर्शयत्। तत्रासौ अमृतसंस्थात्र योजनायाः अन्तर्गतानां पुनर्विकसितानां कामाख्यागुरी तामलुक हल्दिया प्रभृतीनां षण्णाम् आधुनिकरेलसंस्थात्राणाम् अपि उद्घाटनं विहितवान्। एतैः कार्यक्रमैः सह प्रधानमंत्री तत्र उपस्थितां विशाल जनसभाम् अपि सम्बोधितवान्। सड़क, रेलवे और पोर्ट इंफ्रास्ट्रक्चर इनसे जुड़ी 18,000 करोड़ रुपए से अधिक की परियोजनाओं का शिलान्यास और लोकार्पण हुआ है। ये प्रोजेक्ट पश्चिम बंगाल और पूर्वी भारत को नई रफ्तार देंगे। प्रधानमंत्री नरेंद्र मोदी कोलकाता नगरस्य ब्रिगेड परेड ग्राउंड इत्यत्र उपस्थितां विशाल जनसभां सम्बोधयन् सर्वादौ तु सर्वेषाम् उपस्थितानां जनानां प्रशंसां विहितवान्। तत्र असौ सोद्घोषमुक्तवान् यत् इतः अभिनवक्रान्तेः दुन्दुभिप्रयोगः श्रूयमाणः अस्ति इति। प्रधानमन्त्रिणा सम्बोधनक्रमे स्वके पश्चिमबंगालराज्यस्य तृणमूल कांग्रेस इत्येतद्दलनेतृत्वयुतं प्रशासनम् आक्षिप्तं यत् राज्यप्रशासनेन एतेन केन्द्रस्य जनकल्याणपराणां योजनानां
लाभः जनतां यावत् न प्रापय्यते अथ सततं भ्रष्टाचारस्य अपराधप्रवर्धनस्य च वातावरणं सम्पोष्यमाणमस्ति इति। लेप की सरकार में अपहरण, हत्या, बलात्कार का वह दौर कोई नहीं भूल सकता। इसलिए बंगाल के आप लोग लेप को हटाकर बड़ी आशा के साथ टीएमसी को लेकर आए। आपने टीएमसी पर भरोसा किया, लेकिन टीएमसी ने लेप के गुंडों और माफियाओं को ही अपनी पार्टी में भर्ती कर लिया। आज बंगाल में अपराधियों को खुली छूट है। आए दिन बहन बेटियों के खिलाफ दिल दहलाने वाले अपराध होते हैं। बंगाल का कोई इलाका ऐसी घटनाओं से अछूता नहीं है। तावत् पश्चिमबंगालराज्ये प्रधानमन्त्रिणा मोदिनः जनसभा समायोजनात् पूर्वमेव तृणमूल कांग्रेस् इत्येतस्य दलस्य कार्यकर्तृभिः भाजपा इत्येतद्दलीयाः कार्यकर्तारः आक्रान्ताः। तृणमूल कांग्रेस् इत्येतस्य दलस्य नेत्र्याः शशि पांजा इत्येतस्याः गृहस्य समीपे जाते एतस्मिन् आक्रमणप्रकरणे भाजपा इत्येतद्दलीयाः कार्यकर्तारः समर्थकाः च व्रणिताः जाताः। भाजपा इत्येतस्य दलस्य आरोपः अस्ति यत् विना उपद्रवस्थितिमपि तृणमूल कांग्रेस् इत्येतस्य दलस्य कार्यकर्तृभिः अस्मदीयाः कार्यकर्तारः समर्थकाः च प्रस्तरक्षेपैः व्रणिताः इति। LPG PNG इत्येतयोः युगपत् प्रयोगविषये केन्द्रप्रशासनस्य महत्त्वपूर्णः निर्णयः जातः अस्ति। सम्बद्धेन मन्त्रालयेन प्रकाशिताधिसूचनानुसारं साम्प्रतं LPG PNG इत्येतयोः युगपत् प्रयोगार्थम् उपभोक्तारः नानुमताः सन्ति। एतस्य निर्णयस्य उद्देश्यं वस्तुतः वातिन्धनवितरणव्यवस्थायाम् अधिकस्पष्टता समानयनं सुशासनस्थापनम् अस्ति। देशे वातिन्धनशिलातैलपराणाम् उत्पादानाम् आपूर्तिं सुचारुतया प्रपूरयितुं प्रशासनेन सततम् उपायाः कार्याणि च अनुष्ठीयन्ते। उपायानाम् उद्देश्यम् अपेक्षायाः आपूर्तेः च मध्ये सन्तुलनस्थापनम् अथ सामान्योपभोक्तॄणां समस्याभ्यः संरक्षणमस्ति। प्रशासनेन स्वके निर्देशविषये वातिन्धनस्य अधिकतमप्राप्त्यर्थमुक्तमस्ति। परिणामतः एतदुत्पादने प्रायः प्रतिशतं 30 मितात्मिकी वृद्धिः अंकिता। देशे तावत् साम्प्रतं 25,000-सहस्राधिकाः वातिन्धनवितरकाः सक्रियतया स्वकार्यमाचरन्तः सन्ति। ध्यातव्यमस्ति यत् भारतं वर्तमाने 40तः अधिकदेशेभ्यः शिलातैलं प्राप्नोति। यत्र स्ट्रेट ऑफ होर्मुज इत्येतं मार्गम् अतिरिच्य अपि अन्येभ्यः सामुद्रिकमार्गेभ्यः प्रायः प्रतिशतं 70 शिलातैलम् आगच्छति। वस्तुतः देशस्य परिष्करणशालाः अपि उच्चक्षमतानुगुणं सञ्चाल्यमानाः सन्ति। प्रशासनस्य कथनमस्ति यत् एतैः उपायैः देशे वातिन्धनस्य अन्यस्य च शिलातैलस्य उत्पादानामपि आपूर्तिः स्थिरा विधीयते, येन उपभोक्तारः कामपि अल्पताम् उत असौविध्यं न अनुभवेयुः। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य असम यात्रां प्रति तत्र सिद्धः भवेत्। तत्र असौ गुवाहाटी नगरस्य प्राग्ज्योतिषपुर चिकित्सकीय महाविद्यालये असम प्रशासनस्य विभिन्न विकास परियोजनानां लोकार्पणं कुर्यात्। ततः असौ वेटनरी प्राङ्गणे खानापारा इत्यत्र आयोज्यमानं युवशक्ति समारोहं सम्बोधयेत्। केन्द्रीय गृह सहकारिता मंत्री अमित शाह शनिवासरे पंजाबराज्यस्य यात्रायां मोगा जनपदस्य किल्ली चाहला स्थाने बदलाव रैली इति परिवर्तनोद्देश्यान्वितां जनयात्रां सम्बोधितवान्। उपराष्ट्रपतिः CP राधाकृष्णन्वर्यः हिमाचलप्रदेशस्य यात्रां विहितवान्। एतस्मिन् अवसरे असौ कांगड़ा जनपदस्य धर्मशालानगरे हिमाचलप्रदेशकेन्द्रीय विश्वविद्यालयस्य नवमे दीक्षान्तसमारोहे मुख्यातिथित्वं निभालितवान्। उपराष्ट्रपतिः स्वयात्रावधौ धर्मशालास्थिते युद्धस्मारके श्रद्धाञ्जलिमपि अर्पितवान्।
पश्चिमेशिया क्षेत्रे वर्धमाने संकटकाले भारतीय नागरिकाणां स्वदेशं प्रति आगमनं निरन्तरं जायमानमस्ति। एयर इंडिया एक्सप्रेस इत्येतौ विमानसमवायौ विशेषतः तावत् इतोपि 270 विशेषविमानसेवाः सञ्चालयिष्यतः इति अवधातव्यतथ्यम्। केन्द्रीय मंत्रिणौ कुमारस्वामी मनसुखमाण्डव्याः च कर्णाटकस्य माण्ड्यानगरे स्वास्थ्यसेवा सुविस्तारिकायाः एम्बुलेन्स् इत्येतस्याः नाम रुग्णवाहिकायाः सोद्घाटनं समर्पणं विहितवन्तौ। अथ 14 कोटिराशेः खेलप्राङ्गणस्य आधारशिलाम् अपि एतौ स्थापितवन्तौ। मनसुखमाण्डव्याः तावत् तत्र सभां सम्बोधयन् प्रधानमन्त्री नरेन्द्रमोदिनः नेतृत्वे खेलपरिवर्तनम् आलक्ष्य विशेषतः सन्दिष्टवान्। असौ अवदत् यत् प्राङ्गणमेतत् क्रीडासु नवीनाध्यायत्वेन सिद्धं स्यात्। माण्ड्यानगरस्य यूनाम् एतत् सम्बद्धान् स्वप्नान् च पूरयेत्। असौ कुमारस्वामिनः प्रयासान् श्लाघयन् अवदत् एतस्याः सफलतायाः पृष्ठे कुमारस्वामिनः सततप्रयासाः सन्ति ये साम्प्रतं यथार्थतां यान्ति। पश्चिमेशिया क्षेत्रे प्रवर्तमान संघर्षकाले ओमानदेशस्य सोहार नामके नगरे एकस्मिन् आक्रमणे अचिरादेव 2 भारतीय नागरिकौ दिवङ्गतौ, अनेके च भारतीय नागरिकाः व्रणिताः अपि। सूचनामेतां विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः सामाजिके सञ्चारपटले प्रकाशितवान्। विदेशमन्त्रालयेन मृतकयोः परिजनान् प्रति स्वसंवेदनाः अभिव्यक्ताः, व्रणितानां स्वास्थ्यलाभाय कामनाः च प्रकटिताः। विदेशमन्त्रालयस्य प्रवक्ता उक्तवान् यत् ओमानदेशे तावत् भारतीयाः स्थानीयप्रशासनस्य तत्सम्बद्धनियुक्तिसंस्थायाः च सम्पर्के सन्ति। संघर्षप्रभावितेभ्यः च भारतीयनागरिकेभ्यः सर्वसम्भवसहयोगः प्रदीयमानः अस्ति इति विशेषः। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ सामाजिके सञ्चारपटले ट्रूथ इत्यत्र स्ट्रेट ऑफ होर्मुज इत्येतत् सम्बद्धं स्वकं वक्तव्यं प्रकाशितवान्। तेन सूचितं यत् अचिरादेव स्ट्रेट ऑफ होर्मुज इत्येतत् ईरानदेशस्य आक्रमणभयात् मोचयिष्यते। तदनुसारम् ईरानदेशस्य सैन्यक्षमता क्षीणा अभवत्, तदापि स्ट्रेट ऑफ होर्मुज इत्यत्र पोताः तत्पक्षतः अवरुध्यन्ते। तावत् ईरानदेशः अधुना एतत् कर्तुं न सम्भवेत्, यतोहि संयुक्तराज्य अमेरिकादेशं समेत्य अनेकदेशानां युद्धपोताः एतस्मिन् क्षेत्रे साम्प्रतं प्राप्नुयुः इति संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतेः दृढं वक्तव्यम्। 4 भारतीय मुष्टिक्रीडकाः अंडर-19 वर्ल्ड बॉक्सिंग फ्यूचर्स कप इत्येतस्याः प्रतियोगितायाः निर्णायकस्पर्धायाम् ऐषमः समर यूथ ओलम्पिक इत्येतस्य तावत् अर्हता परा अस्ति एषा प्रतियोगिता इति क्रीडाप्रेमिभिः सुविज्ञातमेव तथ्यम्। प्रियाः संस्कृतसमीक्षकाः, वार्तावली वीक्षकाः, संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावली कार्यक्रमस्य प्रसारणं ह्यः सायं 7:30 दृष्टवन्तः एव भवन्तः। तावद् यैः अपि एतत् प्रसारणं न दृष्टं स्यात् तैः पुनरपि एतस्य एव कार्यक्रमस्य पुनः प्रसारणम् अद्य प्रातः 7 द्रष्टुं शक्येत इति वयम् एतत् प्रचारचलच्चित्रमाध्यमेन स्मारयामः। अकामद्वेष संयुक्त मनुरज्यन्ति मानवा। चतुर्भिश्या प्रकारैः विद्या उपयुक्ता भवति। आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन। प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।